अस्तु, आरम्भं करोतु महोदय। वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवति मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। नमो गुरुभ्यो नमः। न श्रूयते महोदय। क्षम्यताम्। अस्तु, गतसप्ताहे वयं किं पठितवन्तः? कुसमासः। कुसमासः। कुसमासः इत्युक्ते किम्? कुत्सार्थे कुत्सार्थे इत्युक्ते निन्दार्थे। निन्दार्थे। उदाहरणं? उदाहरण कुत्सित कुपुरुषः कुत्सितः पुरुषः। कुपुरुषः, कुत्सितः पुरुषः। कुसमासः अपि नै प्रभृतया इत्यस्य प्रभेदः अस्ति। अद्य अग्रे एकः अन्यः समासः अपि अस्ति नै प्रभृतये, प्रादिसमासः इति तस्य नाम। यथा वयं दृष्टवन्तः, नै प्रभृतये पञ्चप्रभेदाः सन्ति। नै तत्पुरुषः, कुसमासः, गतिसमासः, प्रादिसमासः, उपपदसमासः। अद्य प्रादिसमासस्य विषये किञ्चित् ज्ञानं प्राप्नुमः। प्रादयः इत्युक्ते किं, कोऽपि जानाति वा? प्र आदि प्र आदि के सन्ति? प्र आदि कानि पदानि सन्ति? प्र इत्युक्ते किम्? उपसर्ग। उपसर्ग। उत्तमम्, उत्तमम्। यत्र पूर्वपदम् उपसर्गः अस्ति तत्र समासः नित्यं भवति। तस्य नाम प्रादिसमासः। उपसर्गाः 22 प्र, परा, अप, सम, अनु, अव, निस्, निर्, दुस्, दुर्, वि, आङ्, नि, अधि, अपि, अति, सु, उत्, अभि, प्रति, परि, उप एते। प्र आदि, प्रादि, प्रादयः बहुवचनरूपम्। प्र अधिकम् अन्ये उपसर्गाः इत्यर्थः। यथा मया उक्तं, यत्र प्रादयः नो चेत् उपसर्गाः पूर्वपदरूपेण भविष्यन्ति, तत्र प्रादिसमासः भवति। अत्रापि नित्यसमासः अस्ति। नित्यसमासः इत्युक्ते किम् इति किञ्चित् अग्रे वक्ष्यामि। परन्तु यत्र
पूर्वपदं प्रादयः भवति। तत् सः प्रादिसमासः। एकवारं पठतु महोदय अर्थम्। उदाहरणं हर्षा महोदय। प्रादयः प्रादिसमासः हम्म, प्रादयः शब्दान्तरेण नित्यं समस्यते। हम्म, प्रादयः अधिकं सुबन्तः। हम्म। प्रगतः आचार्यः प्राचार्यः। प्रगतः आचार्यः प्राचार्यः। प्राचार्यः इति समस्तपदमस्ति, तस्य विग्रहमस्ति प्रगतः आचार्यः। प्राचार्यः पदस्य इत्यस्य पदस्य अर्थः अस्ति मुख्याध्यापकः, प्रधानाध्यापकः। प्रगतः इत्युक्ते किम्? कोऽपि जानाति? प्रपितामहः अस्ति। तत्र प्र इत्यस्य अर्थः कः? One generation अग्रे। अग्रे। उत्तमम्। एवमेव In प्रगतः। knowledge, in knowledge it is more. नालेज् वदतु, प्रमोशन् रूपेण भवतु, किमपि। यः आचार्यस्य अग्रे गतः। अग्रे इत्युक्ते नाट् वैल् वाकिङ्ग् गोयिङ्ग् इन् फ्रण्ट्, एवं न पदवीरूपेण अग्रे अस्ति, नालेज् रूपेण अग्रे अस्ति इत्यर्थे। प्रपितामहः। पठतु महोदय कृपया, हर्ष महोदय। प्रगतः इत्युक्ते अग्रे गतः। यथा प्रपितामहः पितामहस्य अग्रे यः गतः अथवा प्रपितामहः। अत्र उत्तमम्। अत्र अग्रे इत्युक्ते लैन् मध्ये अग्रे एवं न, चलनसमये अग्रे यः गतः एवं न। सः पूर्वं पितामहः आसीत्, इदानीं तस्य वंशे एकः नूतनः कोऽपि जातः, तस्य प्रमोशन् आगच्छति। So he was a grandfather, now he became a great grandfather. So he was grandfather. He moved ahead, agre gataha, moved ahead to the position of prapitamaha. एवं अर्थम एवं अर्थम स्वीकर्तव्यम्। अवगतं वा? अस्तु, अग्रे अपि पठतु महोदय। अभिगतः मुखम् अभिमुखः। अभिमुखः इत्युक्ते किम्? इन् फ्रण्ट्। उत्तमम्। अतः अभिगतः इत्युक्ते use this as a clue. प्रगतः अग्रे गतः, अभिगतः in front इत्युक्ते किं वक्तुं वदामः अत्र? in front संस्कृते किं भवति? सन्मुखः। अग्रे आगतः, समीपम् आगतः एवं। अभिमुखः अभिगतः, मुखम् अभिमुखः। अत्र पश्यन्तु, प्राचार्यः, अत्र पदस्य विग्रहे गतः इति एकं नूतनं पदम् आगच्छति। एवमेव अत्रापि अभिमुखः अस्ति, अभिगतः इति एकं नूतनं पदम् आगच्छति।
अग्रे अपि पश्यामः। मधुमती महोदय, भवती पठतु कृपया। नमस्ते महोदय। नमस्ते। अतिक्रान्तः देवः हा, अतिदेवः। इत्युक्ते किम्? अतिक्रान्तः मीनिंग हा, किमस्ति? ग्रेटर देन। उत्तमम्। हा, देवस्य अधिकः देवः। हा, अतिक्रान्तः देवः अतिदेवः। अतिदेव। अत्रापि पश्यन्तु, पूर्वपदम् अति अस्ति, उत्तरपदं देव अस्ति। पूर्वपदम् अभि, उत्तरपदं मुख, पूर्वपदं प्र, उत्तरपदम् आचार्य। परन्तु विग्रहवाक्ये घट इति एकं नूतनं पदम् आगच्छति। अत्र क्रान्त इति एकं नूतनं पदम् आगच्छति। एतदपि विगतः पठतु। हा, विगतः अर्थात् व्यर्थः व्यर्थः। अर्थः कः? मीनिंगलेस। अत्रापि वि इति पूर्वपदम्, अर्थ इति उत्तरपदं, गत इति नूतनपदं विग्रहवाक्ये अस्ति। एतत् पठतु। शोभनं भाषितं सुभाषितम्। अर्थः कः? Something that tells, I mean something that's good. Shobhanam subhashitam. संस्कृते किम्? सत् विषयं अस्तु। तत्र पूर्वपदं सु भाषितं, परन्तु शोभनम् इति विग्रहवाक्ये दृश्यते। प्रशान्त महोदय, प्रयत्नं करोतु एतत्। आं महोदय। शोभनः जनः। सुजनः सज्जनः सुजनः सुजनः शोभनः जनः सुजनः। एतत् प्रयत्नं करोतु। दुराचारः पुरुषः। दुष्पुरुषः। दुष्पुरुषः। उत्तमम् उत्तमम्। दुष्पुरुषः। अत्र दुः पूर्वपदं, परन्तु विग्रहवाक्ये दुराचारः इति आगच्छति। अन्तिमम् एतत् प्रयत्नं करोतु। Should I? भवानेव। Okay. प्रतिगतः अक्षम्। प्रत्यक्षम्। प्रत्यक्षः। उत्तमम्। प्रत्यक्षः इत्युक्ते प्रत्यक्ष in front of अक्षिणः अग्रे। you can see. वदत्। अहं देवं पश्यामि। प्रत्यक्षं पश्यामि। एवं वा? न वाक्यम्, उदाहरणवाक्यम्। अस्तु। अत्र अपि प्र इति पूर्वपदम्, अक्ष इति उत्तरपदं, परन्तु अत्र किमपि नूतनं पदम् इति विग्रहवाक्ये आगच्छति। एतत् सर्वम् अस्वपदविग्रहवाक्यम् इति उच्यते। स्वपद उदाहरणार्थं ग्रामगतः
तस्य विग्रहवाक्यं किम्? ग्रामं गतः। ग्राम महोदय पूर्वपदं गतः, उत्तरपदं ग्रामं गतः, ग्राम गतः। तत्र यत्पदं पूर्वपदमस्ति, तत् यत्पदम् उत्तरपदमस्ति, तदेव विग्रहवाक्ये दृश्यते। किमपि नूतनं पदं न आगच्छति। परन्तु प्राचार्यः प्र आचार्य प्राचार्यः विग्रहे तु प्रगतः आचार्यः। सो एकं नूतनं पदं गतः इति आगच्छति। स्वपदं नास्ति। स्वपदम् इत्युक्ते समस्तपदे यानि पदानि सन्ति तान् विहाय किमपि अन्यं नूतनं पदं यत्र विग्रहे दृश्यते तस्य प्रभेदः अस्ति अस्वपद विग्रहवाक्यम्। ग्रामगतः स्वपद विग्रहवाक्यम्। विग्रह मध्यमपद लोपी समासे अपि तादृशमेव अस्ति किल? लोपे तादृशं कथम्? उदाहरणं कोदण्डं कोदण्डं धरः कोदण्डधरः रामः कोदण्डरामः। मध्यमलो न शाख वयं दृष्टवन्तः किल? शाकप्रियः किमस्ति? राजा राजा पार्थिवः शाकपार्थिवः शाकप्रियः पार्थिवः। प्रायः तद् अस्वपदं वा न वा अहं दृष्ट्वा वदामि। अहं सम्यक् न जानामि। परन्तु एकः अन्यः प्रश्नः अस्ति। बहुव्रीहि समासं स्वीकरोतु। किमपि पीताम्बरः तस्य विग्रहं किमस्ति? पीतम् अम्बरं यस्य सः, तत्र यद् तद् आगच्छति। पीताम्बरः स्वपदविग्रहं वा अस्वपदविग्रहं? स्वपदं विग्रहम् एव। किमर्थं? यद् तद् अपि आगच्छति किल? तस्य गणना मास्तु इति मन्ये। प्रायः यद् तद् केवलं तत्र अर्थस्य अवगमनार्थमेव अस्ति। नूतनं पदं किमपि न आगच्छति। किञ्चित् तत्र नुवान्स् अस्ति। अवगतं वा? स्वपदविग्रहः अस्वपदविग्रहः। कुत्सितः पुरुषः कुपुरुषः तस्य प्रभेदः कः? तद् सुजनः सुभाषितं तादृशमेव किल तदपि? अस्वपदविग्रहं वा स्वपदविग्रहं वा? स्वपद। कुत्सितः पुरुषः कुपुरुषः। कु पूर्वपदं, पुरुष उत्तरपदं। तद् कुत्सित इति संक्षेपरूपेण अस्ति इति कारणात् तदपि स्वपदविग्रहः इति न वा? एवं न, तदपि अस्वपदविग्रह प्रभेदे आगच्छति। तस्य विषये अहमपि सम्पूर्णं मम अपि सम्पूर्णज्ञानं नास्ति। अहम् अग्रे किञ्चित् शोधनं कृत्वा वक्ष्यामि। अस्तु, तावदेव प्रादिसमासस्य विषये। अग्रे रघुवंशस्य अग्रिमश्लोकं पठिष्यामः। 10मः श्लोकः। पूर्वस्मिन् श्लोके किम् अभवत्?
नन्दिन्याः सेवां नन्दिन्याः सेवा कः करोति? दिलीपः करोति। कीदृशं करोति? प्रदक्षिणातः दिलीपः करोति। कीदृशं वस्तुतः भवत्या यदुक्तं तत् सत्यमेव, परन्तु पूर्वस्मिन् श्लोके केवलं दिलीपः कथं भिन्न भिन्न सेवां करोति इति वयं अस्माभिः दृष्टं। कीदृशं भिन्न करोति? भिन्न भिन्न प्रकार इति दिलीपः अतः रुचिकरः आसाद् प्रशान्त् महोदय वदतु। भाषानां दायति और मुख पूरिते ददाति। सत्यं। खर्जनै खर्जनं करोति। खर्जनं करोति नियन्त्रणं करोति नन्दिन्याः नियन्त्रणं न करोति स्वच्छन्द करोति एकमन्यमपि करोति किल। यदि मक्षिकाः आगच्छन्ति तदा तान् किं करोति? निष्कासयति। तदनन्तरं तत्तु पञ्चमः श्लोकः रघुवंशे। अस्मिन् वर्गे तदनन्तरं दशमः श्लोकः अस्ति। तस्मात् पूर्वं श्लोकद्वये दिलीपः नन्दिन्याः सेवा कथं करोति इति अन्यानि उदाहरणानि सन्ति। यथा सा तिष्ठति सः अपि तिष्ठति, यथा सा निद्राति सः अपि निद्राति, सा खादति चेत् तदा एव सः अपि खादति। एवं तस्य परिचर्या सः कथं करोति इति अन्यानि उदाहरणानि सन्ति। तदनन्तरं दिलीपस्य विवरणं अस्ति। कीदृशः चक्रवर्ती सः अस्ति इति उदाहरणानि सन्ति। अष्टमश्लोके नवमश्लोके दशमश्लोके अपि कंटिन्यूएशन अस्ति। कीदृशः राजा अथवा चक्रवर्ती अस्ति दिलीपः इति। मधुमती महोदय पठति वा? प्रयत्नं करोमि। उत्तमं, करोतु। मरुत्प्रयुक्ताश्च मरुत्सखावं तम् अर्च्यम् आराधभिवर्तमानम्। सम्पूर्णं पदं पठतु। आरात् अभिवर्तमानम्। तम् अर्च्यम् आरात् अभिवर्तमानम्। अर्च्यम् आरात् अभिवर्तमानम्। अवाकिरन् बाललताः प्रसूनैः आचलः
आचार आचार प्रसूनैः आचार लाजैः लाजैः इव प्रसूनैराचारलाजैरिव प्रसूनैराचारलाजैरिव पौरकन्याः। उत्तमं सम्पूर्णं श्लोकमेकवारं पठतु। मरुत्प्रयुक्ताश्च मरुत्सखाभं तमर्चमारादभिवर्तमानम् अवाकिरन् बाललताः प्रसूनैराचारलाजैरिव पौरकन्याः। उत्तमं। मरुत्प्रयुक्ताश्च मरुत्सखाभं तम् अर्च्यम् आराधभिवर्तमानम् अवाकिरन् बाललताः प्रसूनैराचारलाजैरिव पौरकन्याः। अर्थं तु सुलभमेव, परन्तु बहवः समासाः सन्ति अत्र। अहं प्रथमं सामान्य अर्थं दर्शयामि। पठतु महोदय। सामान्यार्थः यथा चक्रवर्तिनः दिलीपस्य उपरि नगरकन्याः अर्चन् पृष्ठधान्याः क्षिप्तवत्यः, तथा मार्गपार्श्वे स्थिताः वायुप्रेरिताः लताः अपि अग्निसदृशस्य दिलीपस्य उपरि पुष्पवृष्टिं कुर्वन्ति। महोदय, there is a background noise from your side. Yeah, that's because of the fan. Just give me a minute, I'll switch it off. Reduce it a little bit, that's enough. महोदय, प्रश्नः हाँ, तत् परीक्षायां हाँ, तादृशसामान्यर्थः ते न दास्यन्ति किल? किमर्थम् इत्युक्ते सामान्यार्थः यथा भवति चेत् अवगन्तुं क्लेशः एव नास्ति किल, क्लेशाय न भवति किल। सत्यं, बहु गद्यसदृशम् अस्ति। सत्यं, परन्तु शिक्षावर्गे तु तेन दत्तवन्तः। किमर्थम् इत्युक्ते केवलं 20 श्लोकाः एव सन्ति। तस्मात् एव परीक्षायामपि एकः वा द्वे वा श्लोकाः आगच्छन्ति। सुभाषितविषये अपि एवमेव अस्ति। So there is a predefined set of shlokas for Anvaya Rachana, predefined Subhashitas. Parikshartham, it will come from that only. So in Siksha, they did not give Samanyartha. कोविदविषये किम् अस्ति अहं न जानामि। अर्थः कः महोदय? चक्रवर्तिनः नगरकन्याः किं कुर्वन्ति? पुष्पवृष्टिः। न न न न न प्रथमवाक्यं पठतु। एतावत् नगरकन्याः किम् अर्चन् इत्युक्ते अर्चन् is to give flowers, पूजितं। सत्यं। क्षिप्तवत्यः। क्षिप्तवत्यः is maybe the flowers that were fallen down or something. न न, क्षिप्तवत्यः, नगरकन्याः क्षिप्तवत्यः।
flowers अत्र किमपि flower नास्ति. Forget about the second part. Oh, okay. Oh, what is Brishtadhanya? We'll come to that. क्षिप्तवत्यः इत्युक्ते किम्? क्षिप्तवती, क्षिप्तवान्, पुल्लिङ्ग क्षिप्तवान्, स्त्रीलिङ्ग क्षिप्तवती, बहुवचनं क्षिप्तवत्यः. Throwing down. Was thrown. Let Madhumati Mahavya try, please. Yeah, the fallen down is what I was. Okay, Kshipta is to throw. Fallen down kutra asti. No, I took the meaning for Kshipta as fallen down. No, Kshepanam krutavatyah. They threw. What did they throw? Brushtadhanyaha. So, mama api brushtadhanyaha ityukte kimapi jnanam nasit parantu पूर्वस्मिन् काले यदा राजानः सन्ति तस्मिन् समये भृष्टधान्यम् इत्युक्ते फ्रैड धान्यम् इति they used to throw just like we throw Haldi dhanyam. akshata in nowadays they used to throw fried dhanya, it seems. Why they chose that, I don't know. Parantu yatha kim Prashant Mahodaya? Grain, is it grain what you're saying? Or? Fried grain, fried. They call it as pori in Tamil. Poha like thing. Oh, evam va. Oh, the one that is used in homas. Yes, that is it. Anu Mahoday, उत्तर भारते यदा मैरिज भवति what was that? Tandulam. Tandulani Shipanti. The rice was Tandulani. Satyam. Haridrayukta Tandulani. Haridra Angla Bhashayam kim? Turmeric. Turmeric. Satyam. Turmeric soaked. Sharada Mahodaya, Bhavati kim uktavati? Homa rice va poha rice va? Kim uktavati? Just fried rice. Pori, they call. They fried paddy and they make that pori. It will be white in color. It is used in homa. It's like a flower-like thing. When we fry the paddy, it becomes a flower-like thing, small thing. They throw it on. They throw it in homa. They throw it in all this religious. So it's just like it. It looks like flower. Oh, okay. Oh, it looks like flowers, so that's why they throw it. Oh, Yes. I see. Dhanyavad. So you used a particular word. What is that? Pori. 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 What language? Tamil. Tamil. They fry it, so it is called a pori. Pori means to fry. To fry. So the rice. That comes. Rice is being fried. It's called a fried rice. It's not the rice. It's Paddy. Paddy that is being fried. I see. Astu. So Dilipasya किं स्वागतार्थं वदतु नो चेत् अर्चनसमये वदतु भृष्टधान्याः क्षिप्तवत्यः काः क्षिप्तवत्यः नगरकन्याः क्षिप्तवत्यः सो दिस इज द फर्स्ट पार्ट सो कीप इट असाइड एवं रीत्या किं भवति लताः पुष्पवृष्टिं कुर्वन्ति अर्थः कः मधुमती महोदय लताः पुष्पवृष्टिं कुर्वन्ति
Mm. The plants were showering flowers. कस्य उपरि? Dilipasya upari. दिलीपस्य उपरि। कीदृशस्य दिलीपस्य उपरि? Agni sadrishyasya. As अग्निसदृशस्य। bright as fire. Yeah. एवम् एवम्। आम्। कीदृशाः लताः? तथा मार्गपार्श्वे स्थिताः वायुप्रेरिताः लताः। मार्गपार्श्वे स्थिताः इत्युक्ते किम्? On the sides of the marga. वायुप्रेरिताः। वायु Is air, but what preritaha? So when do flowers fall from plants? When it is tossed by the air. When the Ah, plants are tossed by the air. so श्लोके किं कविना किम् There उच्यते? is upamanam to उत्तमम् उपमानम् अस्ति, सत्यम्। यथा पूर्वस्मिन् समये, यस्मिन् समये दिलीपः चक्रवर्ती आसीत्, तस्य उपरि नगरकन्याः मृष्टधान्याः क्षिप्तवत्यः। एवं रीत्या एव लताः अपि पुष्पाणि वर्षन्ति। यस्मिन् समये वायु आगच्छति तस्मिन् समये pushpavrushti. पुष्पवृष्टिः भवति। So what is the Kavi trying to say here? That Dilipa is being admired, or his work is being admired by nature. सत्यम्। अस्मिन् समये सः राजा नास्ति, चक्रवर्ती नास्ति, वने अस्ति, किरीटं नास्ति, तस्य किमपि नास्ति, साधारण वस्त्रान् धरति सः। तदापि तस्य कान्तिः अस्ति। कीदृशः कान्तिः? अग्निसदृशः कान्तिः। तस्य कान्तिः एवम् अस्ति, प्रकृतिः अपि पुष्पवृष्टिं करोति। उत्तमश्लोकः, वेरी नैस् श्लोकः। महोदय, प्रश्नः। तत्र दिलीपस्य उपरि नगरकन्याः अर्चन्त्यः इति अगन्तव्यं किल? Now, Archan is as they do the puja. So, I was also wanting to ask that, Mahodaya. Archan Kshiptavatyaha. I mean, so as they do the puja, the grains fall down. That's what I thought it was. Fall down now, fall down now. They are I mean, throwing. for doing the puja, or they did the puja by throwing. So that is why it is Archan is what I thought. न अर्चन् इति एव, परन्तु तस्य स्त्रीलिङ्ग बहुवचनं तु अर्चन्त्यः एव किल? नगरकन्याः अर्चन्त्यः क्षिप्तवत्यः इति। अर्चन इति Archan is for Brishta Dhanya. शत्रु प्रत्यय किल? Yeah, Shatru, yeah. आम्. So you are saying it should be स्त्रीलिंग बहुवचन. आम्. अर्चत् इति आगच्छति किल? अर्चत्, अर्चन्ति, अर्चन्ति, अर्चन्त्यौ, अर्चन्त्यः। उत्तमम्। It is not ready. It is not referring the Kanya. It is referring Brishta. That's what I also said. So I also न मम उद्देश्यम् अस्ति अत्र at the time of doing the archana they threw the brishta dhanyah. That is what I meant to say here. अर्चयितुं
वदामः वा? न अर्चन्त्यः एव आगच्छति किल ते तत् अहं कुर्वन् पृष्ठधान्याः कुर्वन् इति आगच्छति किल तादृशम् अतः वयं कुर्वत् तस्मिन् समये अर्चनां कर्तुं समये पृष्ठधान्याः क्षिप्तवत्यः सत्यम् अर्चन्त्यः उत्तमं धन्यवादः सत्यं स्त्रीलिंग बहुवचनम् अत्र उचितमस्ति धन्यवादः महोदय अस्तु मधुमती महोदय पदविच्छेदः मरुत् प्रयुक्ताः च मरुत् सख अभावम् अभां आभं मरुत् सख आभम् एकक्षणम् प्रथमपदस्य किम् मरुत् प्रयुक्ताः च मरुत् प्रयुक्ताः च मरुत् सख आभं तम् अर्च्यम् आरात् अभिवर्तमानम् अवाकिरन् बाललताः प्रसूनैः आचारलाजैः इव पौरकन्याः मरुत् प्रयुक्ताः च मरुत् सख आभं तम् अर्च्यम् आरात् अभिवर्तमानम् अवाकिरन् बाललताः प्रसूनैः आचारलाजैः इव पौरकन्याः महोदय सखा आभम् एव किल सखा आभं तदपि तत्रापि सवर्णदीर्घसन्धिः एव किल सखा इति आगच्छति वा अग्रे अस्ति तस्य विषये मरुत् समाससमये दीर्घमस्ति वा न सत्यं कृष्णसखः एव आगच्छति सखा एव सत्यं परन्तु समासविषये तु ह्रस्वम् आगच्छति सन्धिविच्छेदं मधुमती महोदय अत्र It is in Padavicheda. I know. I'm showing so that you are asking me. Okay. Marut prayuktaha. Marut prayuktaha. Cha marut sakha. No. Mayik prayuktaha plus cha become mayik pratascha. What sandhi? Shutva sandhi. Shutva sandhehe पूर्वं किमपि अन्यम् अस्ति वा? विसर्ग सकारादेशः सकारादेशः श्चुत्वं अत्र मरुत् सख आभं सवर्ण दीर्घ सन्धिः अत्र सन्धिः अस्ति वा? that is I'm not getting the name. It Anuswara Sandhi. Anuswara Sandhi. Tamarchyam atra sandhihi asti va? No, it is compound word tamarchyam. Tam plus archyam, tamarchyam. Arat abhi vartamanam. Aradhapi vartamanam. Jashtra sandhihi. अत्र आराधभि वर्तमानम् अवाकिरन् बाललताः अवाकिरन् बाललताः
सन्धिः अस्ति I वा? mean, I'm just looking at how the word is split. अवाकिरन् बाललताः Avakiran, भवती एव उक्तवती. Avakiran Balalataha. So there's no sandhi there. Then Prasunaihi Acharalajehi. So Prasunaihi, there is a Visarga Repadeshaha. So Prasunair Acharalajehi. Then Acharalajehi. Again Visarga Repaha उत्तमम्. Repadeshaha. तावदेव. मरुत्प्रयुक्ताः च मरुत्प्रयुक्ताश्च विसर्गस्य सकारादेशः अनन्तरं श्चत्वं मरुत्सख आभं सवर्णदीर्घसन्धिः सखाभं तम् अनुस्वारसन्धिः आरात् अभिवर्तमानं जष्ट्वं प्रसूनैः आचार रेफादेशः आचारलैजैः इव विसर्गरेफादेशः. अत्र एकः अन्यः अस्ति. अवाकिरन् बाललताः प्रसूनैः. अत्र विसर्गस्य अर्धं जिह्वामूलीयः. महोदय उपध्मानीयः महोदय. उपध्मानीयः करेक्ट. लेखनसमये नास्ति, वचनसमये अस्ति. तदनन्तरं प्रतिपदार्थम्. मरुत्प्रयुक्ताः. मरुत् इत्युक्ते किम्? वायुः. प्रयुक्तः प्रयुक्ताः is it's pullinga shabdah. Prathama bahuvachanam. And this is akaranta shabdah. सम्पूर्णं वदतु. So akarantaha pullingaha prathama vibhakti bahuvachanam. प्रातिपदिकं किम्? Pratipadikam is marut prayukta or prayukta. अर्थः कः? I mean moved by वायु प्रेरिताः. Vayu preritaha is moved by Vayu. संस्कृते वदतु, आङ्ग्लभाषायां प्रेरिताः अहं न जानामि. समानवाक्यं समानपदम् अहं न जानामि. च is अव्ययम्. and marut sakha abham. sakha वायुः. वदतु. Sakha is sakha abham. I don't know the meaning. Abham. कोऽपि जानाति वा? भा साधारणतया भा इत्युक्ते प्रकाशः, कान्तिः. भास्करः, भानुः, एवं रीत्या. So akaranta marut sakabha pullinga shabdam, and it is dvitiya ekavachanam. मरुत् इत्युक्ते वायुः, सखा इत्युक्ते मित्रम्, आभ
अत्र सदृशं भा इति आम्, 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 कान्तिः अहम् अग्रे वक्ष्यामि अत्र आभ इति सदृशम् अत्र समस्तपदस्य द्विविधं विग्रहमस्ति so it can be taken as sadrusham or kanti we will see when we do the vigraha Ram Narayan Mahoday Sakha Artham. I'll come to that Sakha ityukte mitram samase sakha iti bhavati यः पठतु यः वायोः मित्रम् इव तेजस्वी अस्ति वायोः मित्रम् अग्निः अग्निः इव तेजस्वी अस्ति वायोः मित्रम् अग्निः अस्ति तस्य सदृशं तेजस्वी अस्ति कः अस्ति तेजस्वी दिलीपः वायुमित्रेण अग्निना सदृशं तम् so he is like the friend of Vayu who is Agni he is resplendent like Vayu like Agni that is what the meaning is avagatam tam is sarvanama shabdah takaranta pullinga tad shabdah तद् अस्ति चेत् तकारान्तः वा दकारान्तः वा तद् शब्दः but it is दकारन्तः तकारान्तः दकारान्तः दकारन्तः दकारान्तः तद् न पुल्लिङ्गः सर्वनाम शब्दः it is tam is द्वितीया एकवचनम् who is it referring to दिलीपः दिलीपम् न अत्र विभक्ति एव अस्ति दिलीपम् अर्च्यम् अर्च्यम् is archya maybe archyam is if it is archya it is akaranta pullingah archya shabdah it is again dvitiya ekavachanam archyam is eligible for a puja or संस्कृते किं भवति eligible for puja arhati पूजाम् अर्हति अर्हति न पुनः प्रयत्नं करोतु eligible for पूजा पूजाम् अर्हम् पूजार्हः पूजाय अर्हः उत्तमम् अर्चितुम् अर्हं पूजार्हं पूजनीयम् एवं पर्यायपदः अवगतम् सर्वेभ्यः अवगतं वा अग्रे आरात् आरात् अकारान्तः आरात् तस्मात् what type of pada is tasmat gruhat it is from so कीदृशं पदम् it is अव्ययम् अव्ययम् अव्ययम्
So yeah, arat, then avyayam, then there is no vibhakti. हाँ, अर्थः अर्थं जानाति वा? Nam. हाँ, समीपं, निकटे, समीपे। मयापि न ज्ञातं, कोशे दृष्ट्वा एव लिखितं मया। हाँ। अत्र कुत्र उपयुज्यते इत्युक्ते यथा दिलीपः समीपम् आगच्छति तस्मिन् समये बाललताः पुष्पवृष्टिं कुर्वन्ति इति. So as he comes closer and closer. महोदय तत्र आभम् इति तेजस् इति अर्थः भवति किल? नो चेत् प्रकाशः इति अर्थः भवति। तत्र अर्थद्वयमस्ति तस्य. विग्रहवाक्यसमये अहं दर्शयामि. सत्यं भवान् यदुक्तं तदपि सत्यम्. अहम् अत्र लेखिष्यामि. सदृशम् इति अन्यः अर्थः अस्ति. अभिवर्तमानम् it is a Shanich form, but he कथम् उक्तवती शानच् अस्ति इति? वर्तमानम् आनमान. yeah. So abhivrit probably. Abhivrit and then Shanich for that. So abhivartamanam. Abhivrit. So I'm not sure about the full pada, but abhivartamana. Okay, Abhivartamana is then Abhivartamana is Pullinga Shabdaha, and it's something like Rajan Akaranta Shabdaha. Rajan na Abhivartamana Rama. Rama. Yeah, Abhivartamana. Akaranta Pullinga Abhivartamana Pullinga Shabdasya Tritiya Ekavachanam again. Tritiya Ekavachanam. Artha kaha? Abhivartamanam is Vidyamanam. Vidyamanam Agatam. Samipam Agatam. Arat Abhivartamanam Samipam Agatam. Samipam Samipe Vidyamanam. Avakiran. Avakiran is it's a verb. Verb, Samskrite kim? Tingantam. Kriyapadam, Tingantam. Kriyapadam, Tingantam. So Kr Avakiran. So I think Kr Dhatu is there. So Kr so Lang Kr Dhatu Lang Roop. परन्तु कृ अस्ति चेत् किरन् एव भवेत् किल. अत्र अवा अपि अस्ति. So ava is ava prefix. अहं न जानामि प्रीफिक्स् इत्युक्ते किम् इति. What is it called? So Avakiran is Avakiran Avakr. So Kartari
कर्तरि प्रयोग लङ् अवा किम् अस्ति? अव it's like the pra and उपसर्गः. उपसर्गः. So तथा एव मया उक्तं सर्वानां पदानां संस्कृते एव वदतु. सर्वे सर्वाणि पदानि avakr kartari lung and parasmaipadi dhatu. अर्थः कः? avakiran क्षिप क्षिपन अवर्षन् अक्षिप्यन् क्षिप्यन् अव कृ कर्तरि लङ् अव इति उपसर्गः. बाललताः अकारान्त स्त्रीलिङ्ग शब्दः. बाललता शब्दः प्रथमा बहुवचनम्. अर्थः कः? लताः लता लताः बाललता. लता इत्युक्ते संस्कृते पादपः पादपः इत्युक्ते वृक्षः. सस्यानि सस्यं सस्यम् इत्युक्ते नूतनं पुष्पं नूतनं वृक्षस्य पूर्व रूपं शूट् इति आङ्ग्लभाषायाम् अस्ति. लता इत्युक्ते क्रीपर् किल. वल्ली वल्लरी बालिकायाः नाम अपि अस्ति किल वल्ली इति. अधिकतया तमिळ्नाडुराज्ये देवालयेषु भगवत्याः नाम तादृशम् एव भवति. पार्वत्याः नाम वा महालक्ष्म्याः नाम वा तादृशं श्रीवल्ली अस्ति. सत्यम्. तत्र बहुवचने वल्यः वल्लर्यः. प्रसूनैः अकारान्त प्रसून पुल्लिङ्ग वा नपुंसकलिङ्ग वा जानामि. प्रसूनैः तृतीया बहुवचनम्. अर्थः कः? प्रसूनैः पुष्पैः कुसुमैः. आचारलाजैः नपुंसकलिङ्गम्. ओके. आचारलाजैः आचारलाज शब्दः अकारान्त आचारलाज शब्दः पुल्लिङ्गशब्दः तृतीया बहुवचनम्. अर्थं जानाति वा? न महोदय. मयापि न ज्ञातं. साम्प्रदायिकैः भृष्टधान्यैः. So the fried rice that is used for in the achara sampradaya. So by those iva is अव्ययम्. अर्थः कः? तेजस् न इव केवलम् इव as उपमानम्. It is सदृशम्. सदृशम्. पौरकन्याः
पौरकन्याः पौरकन्याः आकारान्त स्त्रीलिङ्ग शब्दः प्रथम बहुवचनं अर्थः कन्याः परन्तु नारी पौर अपि अस्ति किल, केवलं नारी वा कन्या वा नास्ति, पौरकन्या। पुरा पुरा इत्युक्ते पुरा इस् सिटी संस्कृत नगर नगरस्त्रीः नागरिककन्याः नागरिकवनिताः। वनिता। उत्तमं, धन्यवादाः। हर्ष महोदय, समासान् वदति वा? हर्ष महोदय अस्ति वा अत्र? ओके, प्रयुक्ताः। मरुत् प्रयुक्ताः। So प्रयुक्ताः is प्रेरिताः, किन्तु समासे प्रगतयुक्ताः। पुनः प्रगतः युक्ताः, just now we प्रादिसमासे प्रयुक्ताः एवम् अस्ति वा तस्य? अहं न जानामि। प्रयुक्ताः महोदय, तस्मिन् विषये ममापि प्रश्नः वर्तते। तत्र प्रायः किञ्चित् डैवर्षन् रूपेण, परन्तु प्रादिसमासविषये उपसर्गरहितपदान् पठितवन्तः किल? तत्र उप इति अपि तत्र गणना भवति वा? उप इति उपसर्गस्यापि गणना भवति वा? प्र, आदि, अति, वि इति अस्ति किल तत्र? उप अपि अस्ति। एवं चेत् उपवृक्षम् इति वयं वदामश्चेत् तत् पुनः भिन्नः भवति किल? भिन्नः भवति, सत्यम्। अव्ययीभावः। वृक्षस्य समीपम् उपवृक्षं, सत्यं। कथम् एवम् अस्ति अग्रे पश्यामः। उत्तमम् उदाहरणम्। अस्तु, प्रायः न महोदय, प्रयुक्त प्रयुज् प्रगतः किं युक्तः वा? प्रायः न। अहमपि न जानामि, अहं जस्ट व्हाट वी स्टडी। सत्यं सत्यं। अत्र व्युत्पत्तिः निष्पत्तिः प्रयुज्यत एवं प्रादिसमासः न। मरुत् प्रयुक्ताः, तत्र समासः अस्ति। मरुत् प्रयुक्ताः। वायुप्रेरिताः इत्यर्थः। वायुप्रेरिताः इत्युक्ते किम्? गुरुणा, सो वायुना प्रेरिताः। वायुना प्रेरिता। सो मरुत् प्रयुक्ता किं भवति समासे? सकारान्त, सो मरुता प्रयुक्ताः। मरुता प्रयुक्ताः, उत्तमं। कीदृशः समासः? तत्पुरुष तृतीयार्थ। तृतीया तत्पुरुषः।
मरुता पुरुषः प्रयुक्ताः तृतीया तत्पुरुषः उत्तमम् अत्र मरुत् सख आभम् तो मरुत्सखा सो मरु अत्र त्रीणि पदानि सन्ति मरुत् अस्ति सख अस्ति आभ अस्ति प्रथमं मरुत् सख इत्यस्य करोतु ओके सख मरुत् इत्युक्ते मित्रं मित्रं हा, सो मरुता मरुतः हा, सखा मरुतः सखा उत्तमम् सो षष्ठी तत्पुरुष हा, सत्यं मरुतः सखा मरुत्सखः अत्र पश्यन्तु सखा इति अत्र अस्ति समस्तपदं तु मरुत्सखः अकारान्तपदं भवति अत्र स्त्रीलिङ्ग पदवत् अस्ति आकारान्तपदम् अस्ति परन्तु अत्र समस्तपदे अकारान्तः भवति महान् राजा महाराजः किल सो राजन् शब्दस्य राजा अस्ति सो महान् राजा becomes महाराजः that नकारान्तपदं becomes अकारान्त महाराजः so similar to that सखी इति इकारान्तपदम् अस्ति तस्य प्रथम एकवचनरूपम् अस्ति सखा सो मरुतः सखा समस्तपदरूपे अकारान्तरूपं स्वीकरोति मरुत्सखः अवगतम् न वा like I didn't understand this. So when you say Maharajaha, so Raja is Rajan, Nakaranta Rajan iti pratipadikam. So when you do Maharaja, then Mahan Raja, correct? So when you do Mahan Raja, because of Nakarasya Lopa, it becomes Maharaja, but then it becomes a Akaranta Pada, Maharajaha. So the Nakaranta Pada becomes Akaranta Pada. Same way here, this is a Sakhi Ikaranta Padam. So just like Rajan becomes Raja in the Prathama Vibhakti Ekavachanam, same way, Sakhi becomes Sakha, Marutaha Sakha. When you do a Samasa, it converts into a Akaranta Padam, Marut Sakha. Idanim avagatam. In Grahakarye, Shashi, Ganga Papam, Shashi Tapam, Atra Shashi Chandraha Asti. परंतु शशि शब्दः ईकारान्त स्त्रीलिंग अस्ति न न न न शशिन् इति प्रातिपदिकम् अस्ति शशिन् शशिन् इति प्रातिपदिकम् मरुतः सखा मरुत्सखः अग्रे मरुत् आभम् Marutsakaha and Marutsakha and then Abha. Right, Marutsakha. So, one second. Atra Dvitiya Ekavachanam Padam Asti. So, we'll add tam here. Marutsakha iva abhatam. Marutsakaha iva abha. Tam. What type of samasa is that?
It's upmana हा purvapadam. हा उपमानपूर्वपद उत्तमम् हा आम् सो परन्तु हा वद उपमानपूर्वक किञ्चित् परन्तु अन्य पदस्य प्राधान्यमस्ति किल ततः आभस्य विषये वयं तु दिलीपस्य विषये वदामः किल ततः बहुव्रीहौ एव भवति अत्र किं वदामि गजानन वाक्यद्वयमस्ति विग्रहवाक्यद्वयमस्ति हम्म, मल्लिनाथव्याख्याने सः लिखितवान् आभः इत्युक्ते आभाति इति आभः उपपदसमासः he who shines इत्यर्थः मरुत्सकः इव आभः अग्निः इव दीप्तः यः अग्निः इव दीप्तः तं सो उपमानपूर्वपद कर्मधारयः सो दट इज वन वे द्वितीयः द्वितीयविधानमस्ति मरुत्सखस्य आभा इव आभा यस्य सः तत् बहुव्रीहि समासः उपमानपूर्वपद बहुव्रीहि अस्तु So here in the second way it is saying he whose Kanti is similar to Marutsaka is similar to Agni. In the first one, Agnihi iva abhaha tam. So here it is directly saying, calling him a light or he who shines. So here in the first way, it is not saying his Kantihi is like Agni's Kanti. Here it is directly calling him Kanti only. अवगतम् किञ्चित् कठिनमस्ति अत्र Yeah, both can come. बोथ कैन कम सत्यं परन्तु द्वयोः अर्थम् अवगतं वा अस्तु अग्नेः कान्तिः एव कान्तिः यस्य सः तदनन्तरं अधिवर्तमानं बाललताः Balalataha. Balalataha. यंग क्रीपर इत्यर्थः आङ्ग्लभाषायां Young creeper. Balalataha. तत्र यंग किम् अस्ति क्रीपर Bala. परन्तु कीदृशं पदमस्ति तस्य वर्णनम् अस्ति किल Balalataha. यत्र वर्णनमस्ति तत्र किं भवेत् वर्णनं नीलः मेघः नील एव मेघः नील इव और यंग क्रीपर सो तस्य विवरणमस्ति किल विशेषणमस्ति विशेषणं बालाः लताः सत्यं बालाः लताः कीदृशः समासः So it's विशेषण भावः विशेषणपूर्वक
पूर्वपद कर्मधारय उत्तमम् आचारलाजैः आचारलाजैः सतृतीया विभक्ति आचार कीदृश आचारस्य लाजः लाजः यस्य no आचारलाजैः by the rice that is used for achara आचारस्य लाजः तैः कीदृशः समासः षष्ठी तत्पुरुष षष्ठी तत्पुरुषः उत्तमम् अत्र बाललताः द्वितीयं रूपम् अस्ति वयं पठितवन्तः किल बालाः च ताः लताः च तदपि साधु एव आचार्यस्य लाजाः तैः षष्ठी तत्पुरुषः पौरकन्याः अन्तिमं समासं पौरकन्याः पौरस्य कन्याः षष्ठी तत्पुरुष परन्तु तत्र पौर इति पदं कीदृशं पदं पुर इति वयं जानीमः नगरम् इत्युक्ते पुरा परन्तु पुर पौर द्वयोः मध्ये सम्बन्धः कः यः पुरेह जीवति यः पुरे वसति जीवति सः पौरः पौरः अत्र तद्धितप्रत्ययः तत् इन्द्रस्य किमपि अस्ति ऐन्द्रः रघोः वंशः वंशं रघु रघोः पुत्रः राघवः so that which belongs to Raghu or atra that which he who resides in a pura is called paura. So we'll study that. Pure bhavati, pure bhavaha, pauraha. It's a tadhita pratyayaha. So pauraha, paurau, pauraha. So pauraha, kanyaha, paura kanyaha. So what is the samasa there? पौरेभ्यः कन्याः एवं चिन्तयतु सिटी गर्ल्स् नगरकन्याः नगरकन्याः लैक् बाललताः ओके नगराः कन्याः सो पौराः कन्याः कीदृश विशेषणपूर्वपद कर्मधारय पौराः कन्याः सिटी गर्ल्स् अवगतम् पौराः च ताः कन्याः च उत्तमं पौराः च ताः कन्याः च सत्यम् झटिति प्रश्नान् पृच्छति वा आम् क्रियापदम् अवाकिरन् अस्ति ओके काः अवाकिरन् मरुत्प्रयुक्ताः न कः पुष्पाणि क्षिपन्ति काः बाललताः सत्यं बाललताः अवाकिरन् किं मरुत्प्रयुक्ताः कीदृशाः बाललताः मरुत्प्रयुक्ताः बाललताः उत्तमम्
किम मरुत् किम अवाकिरन् मरुत् सखाभम किं वा द्वितीया विभक्ति हाँ, मरुत् सखा तम तम सो कम कम सॉरी हाँ कम अवाकिरन् तम तम अवाकिरन् हाँ, कीदृशं तम हाँ, मरुत्सखाभं तम उत्तमम हाँ, अर्च्यम् किम अवाकिरन् पुनः कम अर्च्यम् कम कम हाँ, कम अवाकिरन् हाँ, अर्च्यम् अवाकिरन् हाँ, कीदृशम् अर्च्यम् अभिवर्तमानम् हाँ, कम अवाकिरन तम दिलीपम अवाकिरन किरण कीदृशम तम मरुत्सखाभम तम पुनः कीदृशम तम अर्च्यम तम पुनः कीदृशम तम अभिवर्तमानम तम कैः अवाकिरन् हाँ, प्रसूनैः उत्तमं कैः प्रसूनैः हाँ। आरात् कुत्र आगच्छति आरात् आरात् बाललता so आरात् and अभिवर्तमानम are related अभिवर्तमानम is विद्यमानम आरात् समीपम समीपे कस्मात् कस्मात् और कुत्र साधारणतया अभिवर्तमानम् पंचमी विभक्त्याः कस्मात् कुत्र अभिवर्तन कि विद्यमानम् अस्ति किल अत्र आम् सो वेर इज ही समीपे अस्ति समीपम् अस्ति कुत्र अभिवर्तमानम् आरात् अभिवर्तमानम् then we have to bring in आचारलाजैः पौरकन्याः काः अभिवर्तमानम् न काः अवाकिरन् काः अवाकिरन् पौरकन्याः कैः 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 अवाकिरन् आचारलाजैः अवाकिरन् then we have to join the yatha and tatha correct तथा आम् so maya evam लिखितम् अस्ति कथम अवाकिरन् यथा पौरकन्याः आचारलाजैः तथा okay. So we saw this in the previous class also, right? Yatha and tatha. Yes. So sarvam militva अन्वयः पठतु कृपया यथा पौरकन्याः तम् आचारलाजैः अवाकिरन् तथा इव मरुत्प्रयुक्ताः बाललताः आरात् अभिवर्तमानम् अर्च्यं मरुत्सखाभं तं प्रसूनैः अवाकिरन् तत्र तात्पर्ये प्रतिपदस्य अर्थं मया लिखितं परीक्षायां किञ्चित् अधिकं लिखन्तु अवगतं वा अवगतम् कथमस्ति श्लोकः सुलभमेव किल यथा भवान् उक्तं सुलभमेव दृश्यते किन्तु प्रथमवारं कष्टं सत्यम् अतिकठिनम् परन्तु सुन्दरमस्ति किल आम् सुन्दरमस्ति उपमानम् उत्तमरीत्या उपमानं दीयते दीयते
अस्तु मङ्गलश्लोकं कृत्वा समापयामः मङ्गलश्लोकं वदतु महोदय ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति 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 ॐ नमो हरिभ्यः ॐ नमो गुरुभ्यः धन्यवादः धन्यवादः महोदय धन्यवादः धन्यवादः महोदय।